सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द दशकं 44 नामकरणवं जातकफलकथनवं गूढं वसुदेवगिरां कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरादत्वो गर्गमुनिः त्वद्गृहं विभो गतवान् नन्दोदनन्दितात्मा वृन्दिष्टं मानयन् अमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विदातुम् उत्सुकतीः यदुवंश आचार्यत्वात् सुनिवृतम् इदमार्या कार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो हि अनन्दनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नामरहसि विभो कृषिदादुणकाराभ्यां सत्तानन्दात्मनां किलाभिलभत् जगत् अगकर्षित्वं वा कथयदर्षिः कृष्णनाम ते व्यतनोत् अन्यांश नामभेदान् व्याकुर्वन् अग्रे च रामादीन् अधिमानुषानुभावं न्यगदत् त्वामप्रकाशयन् पित्रे सृह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः दुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यति बहुधरदैत्यान् नेष्यति निजबन्धुलोकम् अमलपथं श्रोष्यसि सुविमलकीर्तिः अस्येति भवद्विभूतिं ऋषिरुचे अमुनैव सर्वदुर्गं दरितास्त कृतास्तमत्र तिष्ठध्वं हरिरेवेदि अनबिलपन् इत्यादि त्वां वर्णयत् स मुनिः गर्गेद निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानः त्वं मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीशा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।